जगन्नाथाय नमो नमः। अहं सोमा कथयामि। अद्य अहम् आगच्छामि जगन्नाथमन्दिरं प्रति। आम्, परन्तु एतत् मन्दिरं पूरीधाम्नि नास्ति। एतत् मन्दिरमस्ति दीघा इति स्थाने। सर्वे पश्यन्तु कथं सुन्दरं मन्दिरम्। सर्वे पश्यन्तु मित्राणि, जगन्नाथमन्दिरं सायंकाले यदा आरती भवति तदा प्रदीपः प्रज्वलति। अस्तु, नमो नमः। अस्तु मित्राणि, इदानीं विरमामि। मम पृष्ठतः गरुडस्तम्भः अस्ति। सर्वे पश्यन्तु। अहम् अन्तः गत्वा एव दर्शयामि। লম্বা করে তোলো, গরুর স্তম্ভটা ভালো আসবে লম্বা করে।